वक्रतुण्ड महाकाय कोटि सूर्य समप्रभा कोटि सूर्य समप्रभा निर्विघ्नं कुरु मे देव निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं सरस्वती नमस्तुभ्यं वरदे कामरूपिणी वरदे कामरूपिणी विद्यारम्भं करिष्यामि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा. You want to chant the other one? Padmapatra Vishalakshi Padmapatra Vishalakshi Padmakesari Varmini Padmakesari Varmini Nityam Padmalaya Devi Nityam Padmalaya Devi Samam Patu Saraswati Samam Patu Saraswati. Okay. So now we'll chant Yadevi sometime till then all of them come. That is very easy. Okay. Ya Devi Sarva Bhuteshu Ya Devi Sarva Bhuteshu Vishnu Mayeti Shabdita Vishnu Mayeti Shabdita Namastasyai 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 Namo Namah Namastasyai Namo Namah Ya Devi Sarva Bhuteshu Ya Devi Sarva Bhuteshu Chetanabhyapi Jadyate Chetanabhyapi Jadyate Namastasyai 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 Namo Namah Namastasyai Namo Namah Ya Devi Sarva Bhuteshu Ya Devi Sarva Bhuteshu Buddhi Rupena Samstita Buddhi Rupena Samstita Namastasyai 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 Namo Namah Namastasyai Namo Namah Ya Devi Sarva Bhuteshu Ya Devi Sarva Bhuteshu Nidra Rupena Samstita Nidra Rupena Samstita Namastasyai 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 Namo Namah Namastasyai Namo Namah Ya Devi Sarva Bhuteshu Ya Devi Sarva Bhuteshu Shuddha Rupena Samstita Shuddha Rupena Samstita Namastasyai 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 Namo Namah
सर्वभूतेषु शक्तिरूपेण संस्थिता शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु जातिरूपेण संस्थिता जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु लज्जारूपेण संस्थिता लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु वृत्तिरूपेण
वृत्तिरूपेण संस्थिता वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु दयारूपेण संस्थिता दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु मातृरूपेण संस्थिता मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा गुरुसाक्षात् परब्रह्मा तस्मै श्री श्री गुरवे